नारायण वासुदेवाय सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। शंकर कर्मजंवा श्रवणजंवा मानजंवा परागम विहितम विहितंवा करुणे तस्मस्वर। जय जय करुणाब्धि श्री प्रभो साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम अम्बे अम्बिके बालिके नमानयति कष्टन सस्यश्वताः सुभद्रिकाङ्गाम्बे दवासिनीम् देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्व त्वमेश्वरी देवी चराचरस्य। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ चरण कमलेभ्यो नमः। सायं पूजनार्थे चन्दनं तञ्जज्ञम्बरेः विप्रौक्षं गुरुगजातमग्रताः तेन देवा अयजन्त साध्या ऋघयश्च ये। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि सौभाग्यमङ्गलद्रव्यसमर्पणम् अहिरिव भोगैः पर्जेति बाहुन् जाया हेतिं भरिबाधमानः हस्तगणो विषवाग्वयूनानि विद्वान् पुमाङ्गुमाग्गुसम्भरिपा पुष्पताः सौभाग्यमङ्गलद्रव्याणि समर्पयामि अवीरं समर्पयामि गुलालं समर्पयामि मृगकालो ध्रुवपुष्पसमर्पणम् ओखधीः प्रतिमो तद्वं दुःखभवतीः प्रसूवरीः अश्वा इव सजितवर्यर्वीरुधाः पारैष्णवाः माल्यादीनि सुगन्धीनि मालत्यादीनि वय प्रभो मयार्पितानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् ऋतुकालोद्भवपुष्पं समर्पयामि सायंकाले उपहार नैवेद्यं निवेदयामि। अन्नपतेन्नस्य नो देशनमेवस्य शुकुमिनाः प्रप्रदातारन्तारिक ऊर्जन्नो देहि द्विपदे चतुपदे चतुरस्त्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष प्रदन्त्वा सत्येन परिखिञ्चामि तेन मुद्राम् अमृतीवृत्य ग्रासमुद्रया नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यं
समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि सद्गुरु साईनाथ देवताभ्यो नमः प्रार्थनापूर्वक नमस्कारं करोमि ఓం సాయి మాస్టర్ 2025వ సంవత్సరం మే నెల 30వ తేదీ. మిత్రులారా, ఇప్పుడు తిరిగి నుంచి ప్రసారమవుతున్న బాబా సమాధి మందిరంలో సాయంత్రపు హారతి అనంతరం బాబాకి పాదపూజ, తర్వాత నివేదన చేయటము మనం చూశాము. మరొకసారి బాబా చరణాలకు శిరస్సు వంచి నమస్కరిస్తూ మనల్ని అందరినీ అనుగ్రహించమని ప్రార్థిస్తున్నాను. వారు మన ప్రార్థన ఆలకిస్తారు, మనల్ని అనుగ్రహిస్తారు. శ్రీ గురు చరణం శరణం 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 శరణం.